यजमानस्य गोत्रोद्भवस्य धनंजय गोत्रोद्भवस्य हरिकृष्ण वर्मा नामधेयस्य तारादेवी नामधेयस्य पैडिपल गोत्रोद्भवस्य पेंटय नामधेयस्य लक्ष्मीकांतं नामधेयस्य नाबिल गोत्रोद्भवस्य सत्यनारायण मूर्ति नामधेयस्य सुब्बलक्ष्मी नामधेयस्य भारद्वाज गोत्रोद्भवस्य पद्मभूषण नामधेयस्य शिरीषा नामधेयस्य मिथुनकुल गोत्रोद्भवस्य श्रीकांत नामधेयस्य अलैक्य नामधेयस्य पेडिकुल गोत्रोद्भवस्य क्रांतिकुमार नामधेयस्य संध्या नामधेयस्य श्रीलकुल गोत्रोद्भवस्य रविकांत नामधेयस्य लता नामधेयस्य प्रत्नस ब्रह्मश्री गोत्रोद्भवस्य भवानी प्रसाद नामधेयस्य सुजाता नामधेयस्य पैडिपाळ गोत्रोद्भवस्य नरसिंहराव नामधेयस्य प्रभावती नामधेयस्य काश्यपस गोत्रोद्भवस्य संतोष कुमार नामधेयस्य वाणी नामधेयस्य पेल्लिकुल गोत्रोद्भवस्य क्रांति कुमार नामधेयस्य संध्या राणी नामधेयस्य रागिल गोत्रोद्भवस्य मधुकुमार नामधेयस्य स्वाति नामधेयस्य विप्पर्ल गोत्रोद्भवस्य शीलम नागेश्वरराव नामधेयस्य नागपद्मा नामधेयस्य नवनोळ गोत्रोद्भवस्य श्रीनाथ नामधेयस्य साई पद्मा नामधेयस्य पैडिपाळ गोत्रोद्भवस्य रामकृष्ण नामधेयस्य साई कुमारी नामधेयस्य धर्मोळ गोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य अरुणा नामधेयस्य वल्लुट्ल गोत्रोद्भवस्य गंगाराम नामधेयस्य अम्माजी नामधेयस्य योगकालास गोत्रोद्भवस्य वेंकट कनक महालक्ष्मी नागेश्वरराव नामधेयस्य विजयलक्ष्मी नामधेयस्य नादेंड्ल गोत्रोद्भवस्य मैनव रमेश नामधेयस्य लक्ष्मी प्रसन्ना नामधेयस्य तेराळ गोत्रोद्भवस्य वेंकट रवितेज नामधेयस्य अन्नपूर्णा नामधेयस्य वनक महर्षि गोत्रोद्भवस्य रमेश नामधेयस्य सुजाता नामधेयस्य मार्कंडेय गोत्रोद्भवस्य सत्यनारायण नामधेयस्य नागमणि नामधेयस्य भारद्वाज गोत्रोद्भवस्य दिट्टकवि मोहन कृष्णमोहन नामधेयस्य विजयलक्ष्मी नामधेयस्य मिथुनकुल गोत्रोद्भवस्य सूर्य रामचंद्र गुप्ता नामधेयस्य पद्मावती नामधेयस्य हरिगोपाल गोत्रोद्भवस्य पिन्निका गोत्रो नामधेयस्य राणी नामधेयस्य गौतमस गोत्रोद्भवस्य मोहनराव नामधेयस्य रमादेवी नामधेयस्य हरितस गोत्रोद्भवस्य श्रीनिवास शास्त्री नामधेयस्य इंदुमती नामधेयस्य वशिष्ठ गोत्रोद्भवस्य विजयवर्मा नामधेयस्य वेंकट पद्माजा नामधेयस्य श्रीवत्स गोत्रोद्भवस्य सुब्रह्मण्य शर्मा नामधेयस्य राजराजेश्वरी नामधेयस्य पडिगशिला गोत्रोद्भवस्य आनंद बाबू नामधेयस्य अरुणा नामधेयस्य यजमानस्य गोत्रोद्भवस्य आत्रेयस गोत्रोद्भवस्य मंडपाक सुरेश नामधेयस्य कृष्णमीना नामधेयस्य ग्रंथशिल गोत्रोद्भवस्य महेश नामधेयस्य विजयलक्ष्मी नामधेयस्य उत्कल गोत्रोद्भवस्य सुधाकर अमृतवल्ली नामधेयस्य भारद्वाज गोत्रोद्भवस्य पद्मभूषण नामधेयस्य शिरीष नामधेयस्य सनातन ब्रह्मश्री गोत्रोद्भवस्य चंद्रशेखराचार्य नामधेयस्य लक्ष्मी नामधेयस्य नैनिकुल गोत्रोद्भवस्य पुन्नाराव नामधेयस्य पद्मावती नामधेयस्य श्रीलकुल गोत्रोद्भवस्य रविकांत नामधेयस्य लता नामधेयस्य मिथुनकुल गोत्रोद्भवस्य ग्रंथि वेंकटद सीताराम गुप्ता नामधेयस्य रत्नकुमारी नामधेयस्य सनकस गोत्रोद्भवस्य रामराव नामधेयस्य रामु नामधेयस्य मिथुनकुल गोत्रोद्भवस्य वेंकटरमण नामधेयस्य धनलक्ष्मी नामधेयस्य पुनगशिल गोत्रोद्भवस्य रामगोपाल नामधेयस्य संध्या नामधेयस्य गौरी गोत्रोद्भवस्य रमणमूर्ति नामधेयस्य आनंद ज्योति नामधेयस्य प्रत्नस गोत्रोद्भवस्य विनुकोंड भवानी प्रसाद नामधेयस्य सुजाता नामधेयस्य शांडिल्यस्य गोत्रोद्भवस्य शंकरराव नामधेयस्य सत्यवती नामधेयस्य गौतमस गोत्रोद्भवस्य मोहनराव नामधेयस्य रमादेवी नामधेयस्य हरितस गोत्रोद्भवस्य श्रीनिवास शास्त्री नामधेयस्य इंदुमती नामधेयस्य बिजिबेल्ल गोत्रोद्भवस्य वाणी नामधेयस्य वंशीकृष्ण नामधेयस्य ज्योति नामधेयस्य सुहासिनी नामधेयस्य पुरीहल्ल गोत्रोद्भवस्य हरिकृष्ण नामधेयस्य सत्या नामधेयस्य कनुमोळ गोत्रोद्भवस्य पिनाकपाणि नामधेयस्य किरणमयी नामधेयस्य पडगशिल गोत्रोद्भवस्य आनंद बाबा नामधेयस्य लक्ष्मी सुधा नामधेयस्य अरुण कुमारी नामधेयस्य यजमानस्य गोत्रोद्भवस्य ताडिपल्ल गोत्रोद्भवस्य वेंकट सुब्बाराव नामधेयस्य माधवी नामधेयस्य देशट्ल गोत्रोद्भवस्य वेंकट कोटिरत्न रामकृष्ण नामधेयस्य उषाराणी नामधेयस्य पराशरस गोत्रोद्भवस्य सारथी नामधेयस्य अनिता नामधेयस्य पेंड्लिकुल गोत्रोद्भवस्य बालाजी नामधेयस्य नागशिरा शिरीषा नामधेयस्य वल्लुट्ल गोत्रोद्भवस्य नरसिंहुलु नामधेयस्य नारायण नामधेयस्य माशांतकुल गोत्रोद्भवस्य वेंकट शिव सत्य किशोर कुमार नामधेयस्य माधवी नामधेयस्य पर्तिचट्टु गोत्रोद्भवस्य वेंकट रामिरेड्डी नामधेयस्य शिवकुमारी नामधेयस्य वनकुल गोत्रोद्भवस्य वेंकट सुब्बाराव नामधेयस्य लक्ष्मी सुवर्ण नामधेयस्य जयमाधुरी नामधेयस्य
వెలుగొందుల గోత్రోద్భవస్య శ్రీనివాసరావు నామధేయస్య విజయకుమారి నామధేయస్య పునగశిల గోత్రోద్భవస్య సాయికృష్ణ నామధేయస్య రజనీ ప్రియా నామధేయస్య పెండ్లికుల గోత్రోద్భవస్య క్రాంతి కుమార్ నామధేయస్య సంధ్యా నామధేయస్య పవిడిపల గోత్రోద్భవస్య విజయకుమార్ నామధేయస్య రజనీ నామధేయస్య పన్నగా ఋషి గోత్రోద్భవస్య మల్లేశ్వరి నామధేయస్య గార్గేశ గోత్రోద్భవస్య సుబ్రహ్మణ్యం నామధేయస్య గాయత్రి నామధేయస్య ధనుంజయ గోత్రోద్భవస్య హరికృష్ణ వర్మ నామధేయస్య తారాదేవి నామధేయస్య ఎడగొట్టు గోత్రోద్భవస్య రమణ నామధేయస్య విజయలక్ష్మి నామధేయస్య కాశ్యపస గోత్రోద్భవస్య సంతోష్ కుమార్ నామధేయస్య వాణి నామధేయస్య శాలంకుల గోత్రోద్భవస్య సూలంకుల గోత్రోద్భవస్య ప్రదీప్ నామధేయస్య వెంకట వేణుమాధవి నామధేయస్య రాగిల గోత్రోద్భవస్య మధుకుమార్ నామధేయస్య స్వాతి నామధేయస్య పెండ్లికుల గోత్రోద్భవస్య క్రాంతి కుమార్ నామధేయస్య సంధ్యారాణి నామధేయస్య శ్రీలకుల గోత్రోద్భవస్య సౌజన్ నామధేయస్య గీతా నామధేయస్య జగడాల గోత్రోద్భవస్య రవీంద్రనాథ్ నామధేయస్య శాంతాలక్ష్మి నామధేయస్య పెండ్లికుల గోత్రోద్భవస్య గుప్తా అనసూయ నామధేయస్య గుప్తా నరసింహ గుప్తా నామధేయస్య పెండ్లికుల గోత్రోద్భవస్య గుప్తా నామధేయస్య అనసూయ గుప్తా నామధేయస్య నరసింహ గోత్రోద్భవస్య గిరిజా నామధేయస్య సంజయ్ నామధేయస్య సింధు నామధేయస్య కాశ్యపస గోత్రోద్భవస్య రవిశంకర్ నామధేయస్య శివశక్తి నామధేయస్య చంద్రోళ్ళ గోత్రోద్భవస్య రామ్మోహన్ రావు నామధేయస్య రమాదేవి నామధేయస్య గురజాడ గోత్రోద్భవస్య మాధవ నామధేయస్య విజయకుమారి నామధేయస్య కౌండిన్యస్ గోత్రోద్భవస్య రమేష్ నామధేయస్య కళ్యాణ్ నామధేయస్య చిత్తుపిళ్ళ గోత్రోద్భవస్య శ్రీనివాసరావు నామధేయస్య లావణ్య నామధేయస్య మార్కండేయ గోత్రోద్భవస్య సత్యనారాయణ నామధేయస్య నాగమణి నామధేయస్య రోషితాయ గోత్రోద్భవస్య సాయి రామ నామధేయస్య జగదా నామధేయస్య కాశ్యపస గోత్రోద్భవస్య నారాయణమూర్తి నామధేయస్య దేవసేన నామధేయస్య సానక బ్రహ్మర్షి గోత్రోద్భవస్య బాబు ప్రసాద్ నామధేయస్య అనురాధ నామధేయస్య నాబిళ్ళ గోత్రోద్భవస్య రవికుమార్ నామధేయస్య నవీన లతా నామధేయస్య ఐనుకుల గోత్రోద్భవస్య పున్నారావు నామధేయస్య పద్మావతి నామధేయస్య గుంటకుల గోత్రోద్భవస్య శంకరగుప్తా నామధేయస్య లక్ష్మీ నామధేయస్య యజమానస్య సిరిశెట్ల గోత్రోద్భవస్య నరసింహారావు నామధేయస్య సుమణి శ్రీ నామధేయస్య పైడిపాల గోత్రోద్భవస్య పెట్టయ్య నామధేయస్య లక్ష్మీకాంతం నామధేయస్య పైడిపాల గోత్రోద్భవస్య నరసింహరావు నామధేయస్య ప్రభావతి నామధేయస్య కాశ్యపస గోత్రోద్భవస్య కామేశ్వరి నామధేయస్య కాశ్యపస గోత్రోద్భవస్య చక్రవర్తి నామధేయస్య రాణి నామధేయస్య జనకలీల గోత్రోద్భవస్య రవీంద్ర నామధేయస్య మంగమ్మ నామధేయస్య వేణోళ గోత్రోద్భవస్య తిరుమలరావు నామధేయస్య హైమవతి నామధేయస్య నాగుల గోత్రోద్భవస్య బాబురావు నామధేయస్య కస్తూరి విజయలక్ష్మి నామధేయస్య భారద్వాస గోత్రోద్భవస్య కృష్ణవేణి నామధేయస్య భారద్వాస గోత్రోద్భవస్య కమలాకర్ నామధేయస్య పెళ్లికుల గోత్రోద్భవస్య క్రాంతి కుమార్ నామధేయస్య సంధ్యా నామధేయస్య మునగాల గోత్రోద్భవస్య రామకృష్ణ నామధేయస్య దుర్గా భవాని నామధేయస్య సాండిస్య గోత్రోద్భవస్య శంకరరావు నామధేయస్య సత్యవతి నామధేయస్య కావడి గోత్రోద్భవస్య ప్రభాకరరావు నామధేయస్య శ్రీలతా నామధేయస్య యజమానస్య సహకుటుంబానాం సబాంధవానాం క్షేమస్థైర్యవిద్యాపజాయిరారోగ్య ఐశ్వర్యాభివృద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ ఫలపురుషార్థం పుత్రపౌత్రాభివృద్ధ్యర్థం వృత్తి వ్యాపారాభివృద్ధ్యర్థం యజమానస్య గోత్రోద్భవస్య ఉల్లుట్ల గోత్రోద్భవస్య నామధేయస్య చంద్రశేఖరరావు పూర్ణ చంద్రశేఖరరావు నామధేయస్య ధర్మజ్ఞాః వెంకట పద్మిని నామధేయస్య అనిరుద్ కుమార్ నామధేయస్య సాయి గాయత్రి ప్రియా నామధేయస్య యజమానస్య గోత్రోద్భవస్య చెప్పయ్యా కాశీ గోత్రోద్భవస్య జై సాయిరామ్ నామధేయస్య శ్రీనివాసరావు నామధేయస్య కామేశ్వరి నామధేయస్య తేజ నామధేయస్య సాగడంబస్య యజమానస్య గోత్రోద్భవస్య నామధేయస్య సానక బ్రహ్మర్షి గోత్రోద్భవస్య ద్వారకా శ్రీ సాయి కృష్ణ నామధేయస్య శ్రీవాణి నామధేయస్య సాగడంబస్య సబాంధవస్య సభాత్మకస్య క్షేమస్థైర్యవిద్యాపజాయిరారోగ్య ఐశ్వర్యాభివృద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ కులపురుషార్థ సిద్ధ్యర్థం పుత్రపౌత్రాభివృద్ధ్యర్థం వృత్తి వ్యాపారాభివృద్ధ్యర్థం అభీష్టఫల సిద్ధ్యర్థం విశ్వజ్ఞ బ్రహ్మర్షి గోత్రోద్భవస్య ధనుంజయ చ నామధేయస్య అనూష నామధేయస్య అరవింద నామధేయస్య
సులోచన గోత్రం సుపర్ణస గోత్రం సుపర్ణస బ్రహ్మర్షి గోత్రోద్భవస్య రవీంద్రాచార్య నామధేయస్య సులోచన నామధేయస్య देवांश नामधेयस्य सहकुटुम्बानां सभान्तवानां सभातृकानां क्षेमस्थैर्यविजयाभयायुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थ काम्यमोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं श्री दत्तात्रेय स्वामी अनुग्रह प्रसाद सिद्ध्यर्थं श्री शिरडी साईनाथ देवता दत्तात्रेय स्वामी देवता दिव्यानुग्रह करुणा कटाक्ष फल सिद्ध्यर्थं श्री दत्तात्रेय दशांश होमं करिष्ये। असेजमानस्य गोत्रोद्भवस्य नामधेयस्य मारुट्ल गोत्रोद्भवस्य भद्रारानामधेयस्य अवशाराणि नामधेयस्य अरदश गोत्रोद्भवस्य वेमुरर्णानामधेयस्य नागश्रीकृष्णानामधेयस्य अरदश गोत्रोद्भवस्य अर्णकुमारी नामधेयस्य नारायणरानामधेयस्य गोकुलगोत्रोद्भवस्य जयलक्ष्मीनामधेयस्य आत्रेयस गोत्रोद्भवस्य दन्तराज वेंकट विजयानामधेयस्य दन्तराज सत्य श्रीनिवासरावनामधेयस्य भारद्वाज गोत्रोद्भवस्य कावूरी अच्युतरामय्य नामधेयस्य सनकुल गोत्रोद्भवस्य श्री पद्मावती नामधेयस्य नागुल गोत्रोद्भवस्य कल्याण बाबू नामधेयस्य गायत्री नामधेयस्य नागुल गोत्रोद्भवस्य उदयनारायण नामधेयस्य पद्मावती नामधेयस्य हरिदश गोत्रोद्भवस्य पाटपल्ल नाग कामराज नामधेयस्य माधवी नामधेयस्य नागुल गोत्रोद्भवस्य मधुसूदन राव नामधेयस्य कमलादेवी नामधेयस्य नागुल गोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य वीरवेणी नामधेयस्य काश्यपस गोत्रोद्भवस्य उपलूरी लक्ष्मी नारायण कुमार नामधेयस्य वेंकट भारती नामधेयस्य भारद्वाज गोत्रोद्भवस्य कावूरी सुब्बलक्ष्मी नामधेयस्य शंकरशंकरराव नामधेयस्य मार्कंडेय गोत्रोद्भवस्य श्रीरंगनाथराव नामधेयस्य साई नागमणि नामधेयस्य पौलालीयसै गोत्रोद्भवस्य सतीश कुमार नामधेयस्य साई मृदुला नामधेयस्य लिखिन चंपा गोत्रोद्भवस्य नीरज लता नामधेयस्य बलवंत गोत्रोद्भवस्य राजाराम नामधेयस्य प्रतिभा नामधेयस्य गुरजा गोत्रोद्भवस्य राजेंद्र प्रसाद नामधेयस्य विद्याधा नामधेयस्य गुरजा गोत्रोद्भवस्य अभिलाष मीना नामधेयस्य धनिकल गोत्रोद्भवस्य अनुज कल्याण विधान नामधेयस्य लिखिनी चंप गोत्रोद्भवस्य चक्रवर्ती नामधेयस्य उमा नामधेयस्य मल्लेपोल गोत्रोद्भवस्य विजय भास्कर रेड्डी नामधेयस्य श्रीवाणी नामधेयस्य मूलकुल गोत्रोद्भवस्य चन्नम शेष श्रीनिवासराव नामधेयस्य मालती नामधेयस्य भारद्वाज गोत्रोद्भवस्य कावूरी वेंकट गोविंद रविचरण नामधेयस्य वेंकट नाग पद्मावती नामधेयस्य कौंडिन्य गोत्रोद्भवस्य कादालम श्रीहरि राजगोपाल नामधेयस्य लक्ष्मी हिरण्मयी नामधेयस्य मल्लिपाल गोत्रोद्भवस्य राविवाटी हेमंत कुमार नामधेयस्य देविका माचरम्म नामधेयस्य बैडपाल गोत्रोद्भवस्य आर श्रीनिवासराव नामधेयस्य राम नागलक्ष्मी नामधेयस्य कौंडिन्य गोत्रोद्भवस्य श्रीराम अश्विनी नामधेयस्य भारद्वाज गोत्रोद्भवस्य श्रावण साई भरद्वाज नामधेयस्य रम्य दुर्गा नामधेयस्य ऋषिभल्ल गोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य नाग वेंकट लक्ष्मी मोहन वंशी साई नामधेयस्य वामदेव गुरुषि गोत्रोद्भवस्य निन्नल सूर्य नागेश्वर शास्त्री नामधेयस्य नागराजकुमारी नामधेयस्य यजमानस्य कुटुम्बस्य गोत्रोद्भवस्य मधुसूदन राव नामधेयस्य सुनीता नामधेयस्य कश्यपाल गोत्रोद्भवस्य तेलगरेड्डी शिवप्रसाद नामधेयस्य भार्गवी नामधेयस्य गोत्रोद्भवस्य वेंकटरमण नामधेयस्य श्रीदेवी नामधेयस्य सांख्यानस गोत्रोद्भवस्य श्रीनिवास परिमोहन नामधेयस्य चंद्रावती नामधेयस्य सौशील्य गोत्रोद्भवस्य श्रीनिवास नामधेयस्य अन्नपूर्णा नामधेयस्य सौशील्य गोत्रोद्भवस्य नागबाबू नामधेयस्य उमालता नामधेयस्य सुदर्शन गोत्रोद्भवस्य पवन कुमार नामधेयस्य बुधनकुल गोत्रोद्भवस्य चोडवरपु वेंकट जनार्दन नामधेयस्य ज्योति नामधेयस्य बैडपाल गोत्रोद्भवस्य गिरिबाबू नामधेयस्य भारद्वाज गोत्रोद्भवस्य बैडपाल गोत्रोद्भवस्य गिरिबाबू नामधेयस्य पवनजा नामधेयस्य भारद्वाज गोत्रोद्भवस्य स्वामी नामधेयस्य
नामधेयस्य पद्मलता नामधेयस्य भारद्वाज गोत्रोद्भवस्य वेंकटरमणमूर्ति नामधेयस्य बेबी कुमारी नामधेयस्य कौतिक्यस्य गोत्रोद्भवस्य नरेश नामधेयस्य देवकी नामधेयस्य गर्गायन गोत्रोद्भवस्य भगीशक्ति सत्यनारायण नामधेयस्य महालक्ष्मी नामधेयस्य दासमण गोत्रोद्भवस्य हरिप्रसाद नामधेयस्य नागमल्लेश्वरी नामधेयस्य आत्रेय गोत्रोद्भवस्य प्रताप नामधेयस्य निर्मला नामधेयस्य रूपेण गोत्रोद्भवस्य ब्रह्मानंद रेड्डी नामधेयस्य श्री पद्मा नामधेयस्य उमा जयंती राकेश रेड्डी नामधेयस्य नेल्लूर गोत्रोद्भवस्य दासरी लावण्य नामधेयस्य पसुलेट गोत्रोद्भवस्य दासरी लक्ष्मी वरप्रसाद नामधेयस्य विजयलक्ष्मी नामधेयस्य पुष्पाल गोत्रोद्भवस्य हरिबाबु नामधेयस्य अन्नपूर्णा नामधेयस्य सनदास गोत्रोद्भवस्य रामकृष्ण नामधेयस्य वरलक्ष्मी नामधेयस्य वैडपाल गोत्रोद्भवस्य स्वर्णकुमारी नामधेयस्य श्रीनिवास नामधेयस्य कुमार नामधेयस्य रेमण गोत्रोद्भवस्य निर्मला कुमारी नामधेयस्य कश्यपस गोत्रोद्भवस्य साई श्रीनिवास नामधेयस्य आदिलक्ष्मी कामेश्वरी नामधेयस्य वैडपाल गोत्रोद्भवस्य वट्लमूडी सुरेश नामधेयस्य सुजाता नामधेयस्य जमनग्नि गोत्रोद्भवस्य कृष्णा नामधेयस्य गंगमणि नामधेयस्य भारद्वाज गोत्रोद्भवस्य पंचाग्नल वेंकटेश्वर शर्मा नामधेयस्य सुभलक्ष्मी नामधेयस्य काश्यपस गोत्रोद्भवस्य बुद्धि विश्वनाथ नामधेयस्य अन्नपूर्णा नामधेयस्य सुपर्णसा गोत्रोद्भवस्य मृदुला नामधेयस्य चंद्रशेखर सोमशेखर नामधेयस्य यजमानस्य गोत्रोद्भवस्य वलुष गोत्रोद्भवस्य राज्यलक्ष्मी नामधेयस्य प्रभाकर नामधेयस्य सनिक चट्ला नामधेयस्य पुलिसिट्ली माधवराव नामधेयस्य गिरिजा नामधेयस्य अर्थस गोत्रोद्भवस्य जोनलगड्ड श्री वेंकट सत्य विश्वेश्वर सुब्रह्मण्य नामधेयस्य जयलक्ष्मी नामधेयस्य आत्रेय त्रैतेश गोत्रोद्भवस्य नेरळ सत्यनारायण नामधेयस्य धनलक्ष्मी नामधेयस्य सालुकुल गोत्रोद्भवस्य तिरुमल नरसिंहराव नामधेयस्य सुवर्ण कुमारी नामधेयस्य आत्रेय गोत्रोद्भवस्य नेरळ प्रवीण कुमार नामधेयस्य कृष्णवेणि नामधेयस्य उदनपावन गोत्रोद्भवस्य सुनीता नामधेयस्य एलिनेरळ गोत्रोद्भवस्य लक्ष्मण रेड्डी नामधेयस्य वरलक्ष्मी नामधेयस्य दिनेश रेड्डी नामधेयस्य स्टार्ट చేస్తాం ओम श्री गुरुभ्यो नमः हरि ओम श्री गोविंदमांबा समेत विराट पोतलूर वीर ब्रह्मेंद्र स्वामिने नमः श्री शिरडी साईनाथाय नमः श्री दत्तात्रेय स्वामिने नमः ओम आचम्य पूर्वोक्त एवं विशेषण विशिष्टाय पूर्व संकल्प अनुसरणेन सानग ब्रह्मर्षि गोत्रोद्भवस्य आदित्य राम नामधेयस्य धर्मज्ञाः सुजाता देवी नामधेयस्य यजमानस्य कश्यप ब्रह्मर्षि गोत्रोद्भवस्य त्रिपुर श्रीनिवास राव नामधेयस्य धर्मज्ञाः लक्ष्मी सुजाता नामधेयस्य काशी गोत्रोद्भवस्य येडुकोंडल नामधेयस्य दुर्गाराव नामधेयस्य वेंकटेश नामधेयस्य यजमानस्य गोत्रोद्भवस्य उत्तमस्य गोत्रोद्भवस्य बालकृष्णराव नामधेयस्य विजय कुमारी नामधेयस्य प्रसाद नामधेयस्य पुष्पलता नामधेयस्य हरीश नामधेयस्य मोहित नामधेयस्य कृष्ण चैतन्य नामधेयस्य तेजस्वी नामधेयस्य वरुण नामधेयस्य यजमानस्य गोत्रोद्भवस्य विलिसट्ल गोत्रोद्भवस्य सुब्रह्मण्य नामधेयस्य सुचरिता नामधेयस्य दीक्षा नामधेयस्य वेंकट श्रीनिवास नामधेयस्य सार्वतांबा नामधेयस्य यजमानस्य गोत्रोद्भवस्य पुनगसल गोत्रोद्भवस्य श्याम कुमार गुप्ता नामधेयस्य पद्मावत नामधेयस्य निहारिका नामधेयस्य चंद्रोल गोत्रोद्भवस्य कनगाल राममोहन राव नामधेयस्य रमादेवी नामधेयस्य वशिष्ठ गोत्रोद्भवस्य अन्ना नामधेयस्य सुपर्णस गोत्रोद्भवस्य श्रीनिवास राव नामधेयस्य रमादेवी नामधेयस्य मुनगसल गोत्रोद्भवस्य राजशेखर नामधेयस्य बिंदुलता नामधेयस्य जनकनोड गोत्रोद्भवस्य वेंकट सत्यनारायण नामधेयस्य प्रमीला राणी नामधेयस्य मित्तु सुंदरम गोत्रोद्भवस्य कोनेटी रामचंद्रन नामधेयस्य पार्वती देवी नामधेयस्य पमिडिपल गोत्रोद्भवस्य वेंकट कार्तिक नामधेयस्य पावनी नामधेयस्य
जनकस्य गोत्रोद्भवस्य वेंकटराव नामधेयस्य सीता नामधेयस्य चिरुकुमाल गोत्रोद्भवस्य बुद्धिबाबु नामधेयस्य नागमणि नामधेयस्य यजमानस्य गोत्रोद्भवस्य कौंडिन्यस्य गोत्रोद्भवस्य मद्दालि वेंकट सूर्य प्रकाशराव नामधेयस्य शारदा नामधेयस्य यजमानस्य गोत्रोद्भवस्य रेचर्ल गोत्रोद्भवस्य गुरुं शेषाराव नामधेयस्य कोटेश्वरम्म नामधेयस्य भारद्वाज गोत्रोद्भवस्य उमामहेश्वरराव नामधेयस्य सुजाता लक्ष्मी नामधेयस्य काश्यपस गोत्रोद्भवस्य कोट्लाचर्लु श्रीनिवास नामधेयस्य विजयलक्ष्मी नामधेयस्य यजमानस्य गोत्रोद्भवस्य आत्रेयस्य गोत्रोद्भवस्य चागंटी वेंकट ललिता नामधेयस्य गौतमस गोत्रोद्भवस्य देवराज दुर्गा नामधेयस्य गौतमस गोत्रोद्भवस्य देशराजु दुर्गा नामधेयस्य कश्यप ब्रह्मर्षि गोत्रोद्भवस्य अनिपेद्दु प्रसाद नामधेयस्य कनक दुर्गा नामधेयस्य शांडिल्यस्य गोत्रोद्भवस्य देवगुप्त श्रीनिवास नामधेयस्य बाला त्रिपुर सुंदरी नामधेयस्य कौशिकस गोत्रोद्भवस्य यल्ला जोस्युल रवि नामधेयस्य लक्ष्मी नामधेयस्य गौतमस गोत्रोद्भवस्य देशराज सीतारामचंद्रमूर्ति नामधेयस्य कनक महालक्ष्मी नामधेयस्य हरितस गोत्रोद्भवस्य मुळ्ळपूडी सीतापति नामधेयस्य वेंकट लक्ष्मी नरसांबा नामधेयस्य श्रावणस गोत्रोद्भवस्य मल्लवरपु कमला नामधेयस्य पम्मिडिपल्ल गोत्रोद्भवस्य नूतक्की वेंकट कार्तिक नामधेयस्य सानक ब्रह्मर्षि गोत्रोद्भवस्य भागवतारी नामधेयस्य मल्लम्म नामधेयस्य मनोब्रह्मास गोत्रोद्भवस्य चिरुकुमल्ली वेंकट रामांजनेयुलु नामधेयस्य अन्नपूर्णा नामधेयस्य हरितस गोत्रोद्भवस्य चिंता वेंकट सुब्रह्मण्यो नामधेयस्य वेंकट रमणी नामधेयस्य कौंडिन्यस्य गोत्रोद्भवस्य मरल राममोहन नामधेयस्य लक्ष्मी कामेश्वरी नामधेयस्य गोगनोड गोत्रोद्भवस्य प्रोसूर वेंकटराव नामधेयस्य पद्मावती नामधेयस्य वल्लेट्ल गोत्रोद्भवस्य कारुमूडी चंचय नामधेयस्य विजयकुमारी नामधेयस्य अम्बिडिपल्ल गोत्रोद्भवस्य तिरुमल शेट्टी रामाराव नामधेयस्य पद्मजा नामधेयस्य नूलुपोगु गोत्रोद्भवस्य नूसम वेंकट रामయ్య नामधेयस्य प्रसन्न लक्ष्मी नामधेयस्य वशिष्ठ गोत्रोद्भवस्य हरिगा विजयलक्ष्मी नामधेयस्य धर्माळ गोत्रोद्भवस्य नायुडु साम्राज्य लक्ष्मी नामधेयस्य यजमानस्य पैसाल गोत्रोद्भवस्य कोटगिरि चिन्नाराव नामधेयस्य सुलोचना नामधेयस्य कंडेल गोत्रोद्भवस्य मंडलपु अनिल नामधेयस्य कविता नामधेयस्य पोगनोड गोत्रोद्भवस्य परचूरी वेणु नामधेयस्य शैलजा नामधेयस्य वशिष्ठ गोत्रोद्भवस्य सागी सत्यनारायण राजु नामधेयस्य प्रियांका नामधेयस्य भारद्वाज गोत्रोद्भवस्य डीएन लक्ष्मी नामधेयस्य मत्स्यपाल गोत्रोद्भवस्य वेणुकांबा आदित्य साई नामधेयस्य संध्याराणी नामधेयस्य श्रीवत्स गोत्रोद्भवस्य राजशेखर शर्मा नामधेयस्य मीनाक्षी नामधेयस्य श्रीशट्ट गोत्रोद्भवस्य केशवरपु सूर्यप्रकाशराव नामधेयस्य नागमणि नामधेयस्य पद्मिशेट्टी गोत्रोद्भवस्य मुल्लिशेट्टी मोहन मुरली सुनीता नामधेयस्य यजमानस्य गोत्रोद्भवस्य श्यालंकायनस गोत्रोद्भवस्य शिवलंक्या श्री नागेश नामधेयस्य भानुमति नामधेयस्य हरितस गोत्रोद्भवस्य मल्लंपल्ली दुर्गा मल्लिकार्जुन प्रसाद नामधेयस्य नागमणि नामधेयस्य गौतमस गोत्रोद्भवस्य अन्नपूर्णा काशी भट्ट नामधेयस्य यजमानस्य गोत्रोद्भवस्य कौंडिन्यस्य गोत्रोद्भवस्य दट्टु जय रामलक्ष्मी नामधेयस्य प्रसन्नं नामधेयस्य यजमानस्य गोत्रोद्भवस्य विष्णुमूर्तल गोत्रोद्भवस्य मुत्यं वेंकट सूर्य कुमारी नामधेयस्य भारद्वाज गोत्रोद्भवस्य पूर्ण राम शेषगिरी नामधेयस्य विजयलक्ष्मी नामधेयस्य शांडिल्यस्य गोत्रोद्भवस्य मुत्यं वेंकटरमण नामधेयस्य नागलक्ष्मी नामधेयस्य पुष्य गोत्रोद्भवस्य श्रीधर समीर कुमार नामधेयस्य पल्लवी नामधेयस्य भारद्वाज गोत्रोद्भवस्य नंबूरी वीरभोग वसंतरायु नामधेयस्य नागशेष कुमारी नामधेयस्य जेडिगाल गोत्रोद्भवस्य पम्मिडिपल्ल नागेश्वरी नामधेयस्य मिदुरपुल गोत्रोद्भवस्य
कल्लेपल्ली रामकृष्ण नामधेयस्य विजयलक्ष्मी नामधेयस्य आत्रेयस्य गोत्रोद्भवस्य चागंटि सुब्रह्मण्य शर्मा नामधेयस्य अगस्य गोत्रोद्भवस्य मंत्रिना सत्य पवन नामधेयस्य विजयलक्ष्मी नामधेयस्य बालवास गोत्रोद्भवस्य कृष्णवेणी नामधेयस्य तक्षस ब्रह्मर्षि गोत्रोद्भवस्य अप्पल भक्तुल कुमारस्वामी नामधेयस्य दुर्गा भवानी नामधेयस्य पुरुषपाल गोत्रोद्भवस्य सांबशिवराव नामधेयस्य झांसी नामधेयस्य कोनल गोत्रोद्भवस्य बापट्ल नागेश्वरराव नामधेयस्य प्रशांति नामधेयस्य शनिशट्ल गोत्रोद्भवस्य उमा शशिकला नामधेयस्य इळवास्य गोत्रोद्भवस्य मिदुरुकुल गोत्रोद्भवस्य मद्दाल बाल तिरुमलनाथ नामधेयस्य सुनीता नामधेयस्य कौंडिन्य गोत्रोद्भवस्य तटवर्ती भीमेश्वरराव नामधेयस्य ब्रह्मरांब नामधेयस्य पमिडिपल्ल गोत्रोद्भवस्य श्यामला नामधेयस्य इळवास्य गोत्रोद्भवस्य देशट्ल गोत्रोद्भवस्य संकीर्ण सत्यनारायण नामधेयस्य राज्यलक्ष्मी नामधेयस्य इळवास्य गोत्रोद्भवस्य श्रीवत्स वसुकुमल गोत्रोद्भवस्य आकुल राघवेंद्रराव नामधेयस्य अरुणादेवी नामधेयस्य इळवास्य गोत्रोद्भवस्य कौंडिन्यस्य गोत्रोद्भवस्य अय्यगारी वेंकट श्रीनिवास नामधेयस्य श्रीशायी नामधेयस्य कौंडिन्यस्य गोत्रोद्भवस्य तटवर्ती भीमेश्वरराव नामधेयस्य ब्रह्मरांब नामधेयस्य कश्यप ब्रह्मर्षि गोत्रोद्भवस्य रविशंकर नामधेयस्य शिवशक्ति प्रत्युषा नामधेयस्य गुंतकुल गोत्रोद्भवस्य शिवस्वरूप नामधेयस्य श्री श्वेता नामधेयस्य नागाल गोत्रोद्भवस्य महेश नामधेयस्य दीप्ति नामधेयस्य यमास्य गोत्रोद्भवस्य अद्भुत गोत्रोद्भवस्य रविसिंहमूर्ति नामधेयस्य जानकी नामधेयस्य पैडाकुल गोत्रोद्भवस्य महेश नामधेयस्य भव्य ज्योति नामधेयस्य पैडाकुल गोत्रोद्भवस्य मंजुनाथ नामधेयस्य तरुणीलता नामधेयस्य यमास्य गोत्रोद्भवस्य कोटंकारी सूर्यबाबु नामधेयस्य गीतावाणी नामधेयस्य सांख्यायन गोत्रोद्भवस्य गोविंद राजकुमार नामधेयस्य इंदिरा नामधेयस्य पैडपाल गोत्रोद्भवस्य मस्तानराव नामधेयस्य उषाराणी नामधेयस्य कश्यप ब्रह्मर्षि गोत्रोद्भवस्य गोपाल राज नामधेयस्य माधवी नामधेयस्य पिंगलास्य गोत्रोद्भवस्य पूर्ण वेंकट साई कोटेश्वरराव नामधेयस्य हेम ईश्वरी लक्ष्मी देवी नामधेयस्य प्रमीला देवी नामधेयस्य वसुलेट गोत्रोद्भवस्य वरद श्रीनिवासराव नामधेयस्य सुभाष नामधेयस्य कमलस्य गोत्रोद्भवस्य आनंद नामधेयस्य नागकनक दिव्या नामधेयस्य यमास्य पैडपाल गोत्रोद्भवस्य रोजा रेणी नामधेयस्य रोजाराणी नामधेयस्य यमास्य गोत्रोद्भवस्य चिट्टिल गोत्रोद्भवस्य सत्यनारायण नामधेयस्य कृष्णकुमारी नामधेयस्य चिट्टिल गोत्रोद्भवस्य सूर्यकुमारी नामधेयस्य लिंडल गोत्रोद्भवस्य पवन कुमार नामधेयस्य कल्याणी नामधेयस्य मूल गोत्रोद्भवस्य रामचंद्र नामधेयस्य विजय नामधेयस्य जयवर्धन महर्षि गोत्रोद्भवस्य नागराजु राजश्री नामधेयस्य यजमानस्य गोत्रोद्भवस्य बुद्ध गोत्रोद्भवस्य कृष्ण रंजित नामधेयस्य उमा भवानी नामधेयस्य बलिशट्ल गोत्रोद्भवस्य त्रिविक्रम नामधेयस्य शांति देवी नामधेयस्य पमिडिपल्ल गोत्रोद्भवस्य गुंडा श्यामला नामधेयस्य पमिडिपल्ल गोत्रोद्भवस्य गुंडा श्यामला नामधेयस्य मिदुरुकुल गोत्रोद्भवस्य मद्दाल तिरुमलनाथ नामधेयस्य सुनीता नामधेयस्य यजमानस्य गोत्रोद्भवस्य बडिशाल गोत्रोद्भवस्य पालपर्ति सद्गुरु मूर्ति नामधेयस्य वरलक्ष्मी नामधेयस्य बडिशाल गोत्रोद्भवस्य पालपर्ति ईश्वर चंद्र नामधेयस्य ममता नामधेयस्य भारद्वाज गोत्रोद्भवस्य अरुणा नामधेयस्य नागुल गोत्रोद्भवस्य विशाल नारायण नाम स्वामी नामधेयस्य यजमानस्य धर्मज्ञ राजकुमारी नामधेयस्य अच्युत गोत्रोद्भवस्य जय कृष्ण नामधेयस्य ऋषा नामधेयस्य पालकाय गोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य राधा नामधेयस्य कौंडिन्यस्य गोत्रोद्भवस्य रत्नकुमारी नामधेयस्य कुशल नामधेयस्य सत्यश्री नामधेयस्य मार्कंडेय गोत्रोद्भवस्य श्रीनिवासराव नामधेयस्य राजराजेश्वरी नामधेयस्य कुटेल गोत्रोद्भवस्य परिमि हनुमंतराव नामधेयस्य भारती नामधेयस्य कौंडिन्यस्य गोत्रोद्भवस्य कामेश्वरी नामधेयस्य उपेट्ल गोत्रोद्भवस्य श्रीनिवास नामधेयस्य मौनिका नामधेयस्य माशांतकुल गोत्रोद्भवस्य श्रीनिवास नामधेयस्य कविता नामधेयस्य सुपर्णस गोत्रोद्भवस्य शैलुक लक्ष्मणराव नामधेयस्य वेंकटरमण कुमारी नामधेयस्य सुपर्णस गोत्रोद्भवस्य श्रीशैलुक शेषेंद्र कुमार नामधेयस्य शुभाराणी नामधेयस्य यजमानस्य
गोत्रोद्भवस्य यजमानस्य गोत्रोद्भवस्य श्रीशैलपु नागवेंकट मणिनामधेयस्य सतीश कुमार नामधेयस्य कार्तिक साई नामधेयस्य ज्योतिरादित्य नामधेयस्य माणिक्य श्रेया नामधेयस्य साईरत्न साहित्य नामधेयस्य यजमानस्य गोत्रोद्भवस्य सन्न नोळ गोत्रोद्भवस्य हनुमंतराव नामधेयस्य पद्मावती नामधेयस्य अर्कस गोत्रोद्भवस्य निजानंद नामधेयस्य सूर्यकुमारी नामधेयस्य पोगनोळ गोत्रोद्भवस्य नाग महेश्वरा नामधेयस्य दुर्गा नाचाराम नामधेयस्य गगन विहारी नामधेयस्य अलैक्य नामधेयस्य इष्का नामधेयस्य पैटिमाला गोत्रोद्भवस्य वेंकटेश्वरराव नामधेयस्य नलिनी नामधेयस्य राधाकृष्ण नामधेयस्य शिरीषा नामधेयस्य अनिल नामधेयस्य लिखितांजलि नामधेयस्य हनुमंतराव नामधेयस्य नागमांबा नामधेयस्य पशुपुलेट गोत्रोद्भवस्य श्रीनु नामधेयस्य सुभाषिणी नामधेयस्य दुर्मिळ गोत्रोद्भवस्य सत्यकुमार नामधेयस्य शिवनाग सतीश नामधेयस्य यजमानस्य गोत्रोद्भवस्य नामधेयस्य मूर्खगोत्रोद्भवस्य गोरपाटी सुनील कुमार नामधेयस्य गोरपाटी हेमंतज्वला नामधेयस्य यजमानस्य अर्घचंदन गोत्रोद्भवस्य भास्करराव नामधेयस्य भार्गव महर्षि गोत्रोद्भवस्य निर्विघ्न नरसैया नामधेयस्य पद्मावती नामधेयस्य हरिदास गोत्रोद्भवस्य परिचन्द्रशेखर नामधेयस्य हेमा सिंधुजा नामधेयस्य भारतदास गोत्रोद्भवस्य वेंकटराजेश्वरराव नामधेयस्य शेष सूर्य प्रभराम नामधेयस्य कौशिक गोत्रोद्भवस्य कमली शर्मा नामधेयस्य प्रमीला नामधेयस्य पद्मजल गोत्रोद्भवस्य पद्मनाभं वेंकट सत्य आदिनारायण गुप्ता नामधेयस्य भारती लक्ष्मी नामधेयस्य वदन पवन गोत्रोद्भवस्य अशोक कुमार नामधेयस्य वेंकटलक्ष्मी नामधेयस्य वसुमल गोत्रोद्भवस्य दासरी वेंकट ज्योतिनाथ नामधेयस्य शारदा मंगल नामधेयस्य रेखल गोत्रोद्भवस्य नमगट भवानेश्वरी नामधेयस्य उदन पवन गोत्रोद्भवस्य डॉक्टर बी अशोक कुमार नामधेयस्य वेंकटलक्ष्मी नामधेयस्य उदन गोत्रोद्भवस्य भुवनेश्वर नामधेयस्य मुरली कृष्ण नामधेयस्य उदन गोत्रोद्भवस्य अरुणपल्ली रविकुमार नामधेयस्य पूजा गौरी नामधेयस्य काश्यप गोत्रोद्भवस्य कुंदेरु राजीव बाबू नामधेयस्य भारद्वाज गोत्रोद्भवस्य वक्कलंका पल्लम राज नामधेयस्य नागलक्ष्मी नामधेयस्य हरिदास गोत्रोद्भवस्य देवरकोंड निजानंद वेद नामधेयस्य सूर्यकुमारी नामधेयस्य कौशिक गोत्रोद्भवस्य विप्रकुंड वेंकट सुब्रह्मण्य नामधेयस्य श्वेता नामधेयस्य पोमूल गोत्रोद्भवस्य अच्युतगाय नामधेयस्य मधुरवाणी नामधेयस्य गोत्रोद्भवस्य रुद्रगिरि नामधेयस्य अन्नपूर्णा नामधेयस्य नागल गोत्रोद्भवस्य वेंकट नामधेयस्य कृष्ण नामधेयस्य भारद्वाज गोत्रोद्भवस्य वेंकट नामधेयस्य नेत्रवर्धनी नामधेयस्य कुमारियाः हरिदास गोत्रोद्भवस्य जानवाड़ विश्वनाथ नामधेयस्य विजयलक्ष्मी नामधेयस्य उच्चाकुल गोत्रोद्भवस्य बलिड सिद्धि वीरेश्वर विश्वेश्वर नामधेयस्य श्रीदेवी नामधेयस्य साई कृष्ण मोहन नामधेयस्य प्रियदर्शि नामधेयस्य उर्गुल गोत्रोद्भवस्य उच्चैशक्ति नामधेयस्य कामेश्वरी नामधेयस्य पैडपाल गोत्रोद्भवस्य ब्रह्म कुमार नामधेयस्य श्रीदेवी नामधेयस्य गोपी गोत्रोद्भवस्य रमय कावेरी नामधेयस्य वेणुगोपाल नामधेयस्य रविरम नामधेयस्य पुण्यश्री गोत्रोद्भवस्य प्रवीण कुमार नामधेयस्य श्रीदेवी नामधेयस्य आत्रेय गोत्रोद्भवस्य प्रताप नामधेयस्य निर्मला नामधेयस्य नीतू नामधेयस्य दिनाकरा नामधेयस्य कौंडिन्य गोत्रोद्भवस्य एमवीएल नरसिंहराव नामधेयस्य विजयलक्ष्मी नामधेयस्य गौतम गोत्रोद्भवस्य नागेश नामधेयस्य दुर्गा भवानी नामधेयस्य हरिदास गोत्रोद्भवस्य गुणगर्ध श्री वेंकट सत्य नामधेयस्य विश्वेश्वर सुब्रह्मण्य नामधेयस्य जयलक्ष्मी नामधेयस्य वासव गोत्रोद्भवस्य वासव महर्षि गोत्रोद्भवस्य मामिल्ल वेंकट सुरेश्वर नामधेयस्य सुषमा नामधेयस्य कश्यप गोत्रोद्भवस्य कृष्णसाई नामधेयस्य पद्मावती नामधेयस्य संगति गोत्रोद्भवस्य वलसट्टे माधव नामधेयस्य गिरिजा नामधेयस्य सानगिरि गोत्रोद्भवस्य लक्ष्मी नारायण नामधेयस्य लावण्य नामधेयस्य भारद्वाज गोत्रोद्भवस्य पंचाग्निल वेंकटेश्वर शर्मा नामधेयस्य सुब्बलक्ष्मी नामधेयस्य तेजो धर्म कुमार गोत्रोद्भवस्य
गोत्रोद्भवस्य कदपुणे उमा महेश्वरानामधेयस्य सुजातानामधेयस्य देवी कामराजनामधेयस्य साई देवांशीनामधेयस्य कुलकुलगोत्रोद्भवस्य हरिकृष्णनामधेयस्य ज्योत्स्नानामधेयस्य साई गोत्रोद्भवस्य साई देवी नामधेयस्य वराल साई सकुटुम्बनामधेयस्य वैदिकुलगोत्रोद्भवस्य उपला लोकेश्वरानामधेयस्य सुब्रह्मण्येश्वरी नामधेयस्य सुनीतानामधेयस्य कौशलसगोत्रोद्भवस्य कोटमराजसमकालीनदुर्गानामधेयस्य श्रीनिवासरानामधेयस्य दायिदत्रेशनामधेयस्य गोत्रोद्भवस्य नैरल्य सत्यनारायणनामधेयस्य धनलक्ष्मीनामधेयस्य देवगोत्रोद्भवस्य लिंगमनेन मणिकुमार फणिकिरणनामधेयस्य श्रावणीनामधेयस्य वैणवगोत्रोद्भवस्य रघुमणि नरेशनामधेयस्य विजयानामधेयस्य शरणगोत्रोद्भवस्य के गोपालनामधेयस्य शारदानामधेयस्य गंगनगोत्रोद्भवस्य वेंकटेश्वरनामधेयस्य प्रणीतानामधेयस्य हरिदासगोत्रोद्भवस्य बलिचंद्रशेखरनामधेयस्य हेमसिंधुजानामधेयस्य बालदासगोत्रोद्भवस्य वेंकटराजेश्वरनामधेयस्य प्रभुनामधेयस्य नल्लूरुगोत्रोद्भवस्य शारदादेवीनामधेयस्य सुदेशबाबुनामधेयस्य देवशेखरगोत्रोद्भवस्य पति बालप्रसादनामधेयस्य रमणीयशेट्टिनामधेयस्य जगदम्बनामधेयस्य त्रैवसिंहगोत्रोद्भवस्य मोटमटिसंटे गोपीकृष्णनामधेयस्य वाणीनामधेयस्य अश्वकुलगोत्रोद्भवस्य मुगला ज्वाला नाग वेंकटेश्वरनामधेयस्य वेंकट विजयलक्ष्मीनामधेयस्य मुद्रेलगोत्रोद्भवस्य बाजी वेंकट सत्यनारायणनामधेयस्य ज्योतिनामधेयस्य मानवगोत्रोद्भवस्य प्रकाशनामधेयस्य सर्वानामधेयस्य सुपर्णगोत्रोद्भवस्य विजय आचार्यनामधेयस्य माधवीनामधेयस्य नल्लूरुगोत्रोद्भवस्य लावण्यनामधेयस्य सुगोत्रोद्भवस्य दासरे लक्ष्मी वरप्रसादनामधेयस्य विजयलक्ष्मीनामधेयस्य पूर्णगोत्रोद्भवस्य बी श्रावणकुमारनामधेयस्य श्रीदेवीनामधेयस्य सनभागोत्रोद्भवस्य रामकृष्णनामधेयस्य वरलक्ष्मीनामधेयस्य भारद्वाजगोत्रोद्भवस्य मयूरीनामधेयस्य कौशलनामधेयस्य कुटकलगोत्रोद्भवस्य विजयशेट्टिनामधेयस्य कामेश्वरीनामधेयस्य वैदिकगोत्रोद्भवस्य नवीनकुमारनामधेयस्य सौभाग्यलक्ष्मीनामधेयस्य वैदिकगोत्रोद्भवस्य श्री रामकृष्णनामधेयस्य केवीएन कुमारीनामधेयस्य सुपर्णगोत्रोद्भवस्य श्रीलक्ष्मणरावनामधेयस्य वेंकटरमणकुमारीनामधेयस्य श्रीशेषेन्द्रकुमारनामधेयस्य सुभाराणीनामधेयस्य नाग वेंकटमणि सतीशकुमारनामधेयस्य कार्तिकसायनामधेयस्य ज्योतिरादित्यनामधेयस्य माणिक्य सुरेयनामधेयस्य साई रत्न साहित्यानामधेयस्य वैदिकगोत्रोद्भवस्य दुर्गा श्रीनिवासप्रसादनामधेयस्य सुभलक्ष्मीनामधेयस्य वेलिशेट्टिगोत्रोद्भवस्य पीवीएन सत्यनारायणनामधेयस्य राधा देवीनामधेयस्य वैदिकगोत्रोद्भवस्य कुमला पट्टाभि रामगिरिनामधेयस्य गायत्रीदेवीनामधेयस्य वैदिकगोत्रोद्भवस्य पी नागेशनामधेयस्य वैदिकगोत्रोद्भवस्य जी ज्योतिनामधेयस्य ज्योतिनामधेयस्य वैदिकगोत्रोद्भवस्य जे रामकुमारनामधेयस्य स्वामी कल्याणनामधेयस्य नागवल्लीगोत्रोद्भवस्य वेंकटरामकुमारनामधेयस्य विजयश्रीनामधेयस्य गौतमगोत्रोद्भवस्य रामानंद पद्म श्रीवारीनामधेयस्य प्रकाशरावनामधेयस्य शिवगोत्रोद्भवस्य गुरुप्रसादनामधेयस्य लक्ष्मीनाथनामधेयस्य वेणुगोत्रोद्भवस्य मुखवाड श्रीनिवासरावनामधेयस्य नागमल्लीश्वरीनामधेयस्य सांख्यायनगोत्रोद्भवस्य राहुल वेंकटरमण शर्मनामधेयस्य गायत्रीनामधेयस्य पद्मगोत्रोद्भवस्य पद्मनाभं वेंकट सत्य आदिनारायण युक्तानामधेयस्य भारतीलक्ष्मीनामधेयस्य नागलोत्रोद्भवस्य यशस्वी प्रसादनामधेयस्य मीनाक्षीनामधेयस्य नागलोत्रोद्भवस्य आत्रेय ब्रह्मगोत्रोद्भवस्य वीरब्रह्मो नामधेयस्य शिवपार्वती नामधेयस्य बालाजी नामधेयस्य अनुराधा नामधेयस्य लक्ष्मी साई सर्वाणि मोक्षज्ञा नामधेयस्य हिमांस्य गोत्रोद्भवस्य भारद्वाज गोत्रोद्भवस्य सुब्रवेटी राधेश्याम सावित्री नामधेयस्य यजमास्य गोत्रोद्भवस्य बादलस गोत्रोद्भवस्य देवरकोंड पंकज कुमार नामधेयस्य राधिका नामधेयस्य सनकस्य गोत्रोद्भवस्य मुरलीकृष्णनामधेयस्य कृष्णप्रिया नामधेयस्य मिथुनकुल गोत्रोद्भवस्य वेल्लंपल्ली रविकुमार नामधेयस्य पूजा गौरी नामधेयस्य यजमानस्य गोत्रोद्भवस्य भास्वंतर गोत्रोद्भवस्य हरिवीरब्रह्मेन्द्र ब्रह्मानंदराव नामधेयस्य पद्मावती नामधेयस्य चिन्निसेट्ला गोत्रोद्भवस्य नाग
यजमानस्य गोत्रोद्भवस्य नाभिगोत्रोद्भवस्य प्रलय कावेरी नामधेयस्य वेणुगोपाल नामधेयस्य ललिताम्मा नामधेयस्य शनकाल गोत्रोद्भवस्य गोपाल नामधेयस्य शारदा नामधेयस्य गुरजाल गोत्रोद्भवस्य राजेंद्र प्रसाद नामधेयस्य सुजाता नामधेयस्य गुरजाल गोत्रोद्भवस्य अभिलाषा नामधेयस्य मीना नामधेयस्य धनुकुल गोत्रोद्भवस्य अनुज कल्याण नामधेयस्य